दुर्गाष्टमी व्रत कथा। अत श्री दुर्गाष्टमी व्रत कथा कदाचिद देवता वृन्देर्विष्टितो भगवान् ऋषि नारदः कौतुकाविष्टे कथयन् विविधान् कथाम् उपविष्टं सुसन्तुष्टं तमोचुर्देवतागणाः देवावुचुः मुने शुम्भो निशुम्भश्च ये चान्ये दुष्टदानवा तान् सर्वान् समरे हत्वा देवी दुर्गा महाबला अस्माकं भयं कृत्वा गता देवी यथा सुखं तर्यापचरितमाहात्म्यं श्रोतुम् इच्छामहे वयं त्वमेव हि द्विजश्रेष्ठः सर्वज्ञ सर्वतो गतः अम्राणां वचः श्रुत्वा सा मुनि ध्यानमाश्रितः ज्ञात्वा देवी कथामदी दिव्यां कथायामास हर्षतः नारदवाच शृणोध्वं देवतास्तयस्या चकितं सर्वं कामदं सर्वामिष्टप्रदं चैव परलोकमहापहम् आसीत् पुरा कृतयुगे राजा हि सोममण्डले चतुरंगबलोपेता सर्वशास्त्रपारगः अनन्तसिद्धिराख्यातास्त्रमन्त्री त्रिकूटेश्वरः कदाचित् श्रुतवान् राजा मित्रवक्तु विनिर्गता कथां पापात्मनां नृणां परलोकं भयापहां मन्त्र्यं परिपच्छ पश्यन्ति कथं यमं अकृत्वा सुकृतं कर्म भोगान् भुक्त्वा यथा सुखम यज्ञदान तपोमिश्च व्रतेनेकेन कर्मणा मंत्रिवाचा ईश्वरः सेव्यतां राजन् स ते श्रेयो विधास्यति इत्युक्तो मंत्रिणा राजा समाराध्य महेश्वरम् जजाप परमः मंत्रं शैवं सर्वार्थसाधनं प्रादुर्भूतो महादेवः सह दिव्यावरप्रदः ईश्वरवाच प्रसन्नोऽहं महाराजा वद किंकरवाणि ते राजोवाच प्रसन्नो यदि मे देवा दिव्या सह जगत्पते धर्म को बद देवेश येनाहं यम साध्वशात् मुक्त सुखी भविष्यामि कृत्वा कर्म याच्छाया ईश्वरवाचा धर्मिर्केतं ते वक्ष्यामि गृहात् गुह्यत्रं नृपः दुर्गा व्रतं महाराजा व्रतानां व्रतं मुतं यस्य करणमात्रेण यमः सन्त्रातमाप्नुयात् राजोवाच केन पूर्व समाचीर्ण कृत्वा किं फलवामाप्यते कर्तव्यं केन विधिर्नावृहि मे परमेश्वर ईश्वरवाच शृणु खतं नृप श्रेष्ठ इतिहास समुद्भवम् आसीत् कृतयोर्पूर्वं द्विजः शिखर संज्ञयः कः अपुत्रो निर्धनः पापी द्विजाचार विवर्जितः परमहिंसा तेश्चरः कुरुः पापी जनप्रियः कदाचिद् विदुषां गोष्ठाया श्रुत्वा धर्ममे से सुतः मनसा चिन्तयामास न किञ्चित् सुव्रतं कृतं किमिदानीं करिष्यामि कथं मे निष्कृत भवेत् इति चिन्ताकुलो विप्रो भार्यां प्राहं स दुःखितः मया कान्ते कृतं पापं परलोकम भयापहं न पश्यामि कथं घोरं यं पापो जिनप्रियम् इत्युक्त्वा भार्या सार्धं तीर्थं यत्रा कृतसत्वरः उदीचीदिशमास्थाय जगाम गहनं वनं घोर तत्समाकीर्ण सर्वमतो भयदर्शनं गत्वा बहुतं दूरं उपसो कृशः सुधी अस्थि चमावष्टितोषो बृखन्नो वृक्षमूलके माया सहितो विप्रः संपसति दिशो दशः अस्मिन्नेव वनोदेशे ऋषि सन्ददर्शः पूज्यन्तम् अस्तुवन्तं कथयन्त शुभाकम् उपगम्य ततस्ताम् अस्तु मुनीन् प्राह सभार्जिकः बधाञ्जलिपूतो भूत्वा नमस्कृत्य पुनः किं कर्म क्रियते विप्रा कृत्वा किं फलमाप्यते विधानं कीदृशं चास्य देवता काञ्च पूज्यते ऋष्यः ऋषिर्वाचुः दुर्गा व्रतं विप्र सर्व पाप प्रनाश्यनः सर्वसिद्धिप्रदं नृणां मोचनं यं चाद भयात् विधानं चास वक्ष्यामि शृणु विप्र समाहितः आश्विनस्यतु मासस्य शुभे काले सीताष्टमी ऊर्जादीत व्रतं मुक्तो यथोक्त विधिना द्विजः दन्तधा वन पूर्वग्नि स्नानं कृत्वा वीक्षणः निर्वनं कुंभ मादाय स्थापित देवता गृहे अस्थाप्येत तत्रम्
दीपं च धृतपूर्णं समुज्ज्वलं रात्रिकाले तु समाप्ति मण्डलं कारयेत व्रती दुर्गा तत्रैव संस्थाप्य महिषासुरमर्दनी ध्यायेद्ये पूज्येद देवीं मूलं मन्त्रेण तत्परः नैवेद्यं विविधं दक्ष्यात् पुष्पाञ्जलिसमन्वितम् अष्टौ पुष्पाणि देयानि फलानि अष्टौ तथैव च अष्टग्रन्थि समायुक्तः कुङ्कुमाक्तः षोडोरकं मन्त्रेणानेन नमो विप्र विन्द्यसेत बाहुमूलके दुर्गे दुर्गे जगद्धात्रो व्रतसूत्रमिद तव धारयामि बाहुमूले तरं देहि यथेप्सितम् एवं निवृत्य पूजाञ्च दद्यात् विप्राय दक्षिणां दिवसे पातितं कार्यं व्रतं सक्तानुधोरतः अपूपं भक्षित वापि भक्तिरेवात्र कारणम् अनेन विधिना कृत्वा दिव्या श्रुत्वा कथामिमां फलमूलासनो भूत्वा तानिशां क्षपेत व्रती विप्रादयाश्चैव ये वर्णात्रियश्चैव द्विजोत्तमा करिष्यति किन्तु व्रतं ये तु ते सर्वं फलभागिनी सम्पूर्णे चाष्टामे वर्षे व्रतस्योज्ञापनं चरे ततो विप्रो विधिं श्रुत्वा नमस्कृत्य पुनः पुनः गिरिः प्राप्य च दृष्ट्वा त्वां चक्रमृतम् ईश्वरवाच तत्प्रसाद महिपाल भुक्त्वा भोगान् मनोहरम् उत्पादय पुत्रान् पौत्राश्च इष्ट यज्ञं स दक्षिणम् आयुष्यन्ते ततो विप्रः सुख मृत्युमवापसः तज्ञात्वा धर्मराष्ट्र क्रुद्ध प्राह ता निजकिङ्करान् मृतोषो कर्मा वै दुजः शिखर संगिकः तमानयत शीघ्रं हि निगृह्य च यथेच्छया धर्मं राजवचः भूत्वा दूता मुदगरः पानयः गताः हष्टा समोनुत्तं द्विजा पापकारिणीं तदृष्ट्वा विस्मृता दूता भीमान् अस्तद्विजोत्तमं दुर्गा गणे परिवृतं शूलशक्तिश्च पापनिभिः उचूर्षवाक्यं ततो दूता गणान् दुर्गां श्रितान् पुनः असो पापी दुराचारो भवद्भिः नीयते कथं त्यक्तेन पापीन विप्रं पलायध्वं यथा सुखं स्नायुपासीन वधेनं ये श्यामो यम मंदिरम इतुक्ता कर्ण्या गणाः सर्वे यमदूतान् भयंकरान् शूनमुद्यम्य सहसा निज धर्वल्लदर्पितः निर्दग्धास्तेजसा तेषां यं दूता पालितः सोऽपि विपुरो विमानस्थो देवी गणसमावृतः देवालोकं तदा गत्वा दुर्गाया पुत्रताङ्गतः ईश्वरवाच कथितं ते मया राजन् गच्छत्वं निजमन्दिरम् इदं व्रतं वरं कृत्वा भुक्त्वा राज्यं कंटकम् अदृष्टो धर्मराज अस्त्वम् अन्ते यस्यासि मत्युरं संसारसागरतरङ्गकूलं विभज्यते वाञ्छति ये मम पुरे सततं निवासं सम्पूज्य मां त्रिभुवनेश किङ्गरीटपादं कुर्वन्तु मङ्गलं करं व्रतमुतर्ममां ते तत्त्वा मां महादेवास्तत्रैव बान्धरधीयत नारदवाच वरं प्राप्य महिपाल प्रणम्य परमेश्वरम् आजगाम निजं राज्यं प्रहृष्टेनान्तरात्मना तमयान्तं समलोक्य सर्वं पुरजनान्त तदा पुरशोभां तपः पूर्णकुम्भपुरः सरां सम्प्रविश्य पुरं राजा समाह्यथ मन्त्रिणं तं सर्वं कथयामास यथादिष्टं कपर्दिना तथा काले तु साम्प्रते आश्विनस्य शीताष्टमी तद्व्रतं कृतवान् राजा सर्वे पौरजनैः सह इदुक्तम् अस्थानुना पूर्वं तेनेव विधिना तदा दृष्ट्वा यज्ञशतं पुण्यं भुक्त्वा भोगान् यथोप्सितान् पालित्वा चिरं पृथ्वीं पुत्रपौत्रसमन्वितः धर्मराजा विनित्यज्य शिवलोकं जगामसः सेवा क्रीडति यत्र स उर्मया सह शङ्करः तस्य तेनोचरालोकः कृत्वा तु व्रतमुत्तमं दुर्गा दिव्या प्रसादेन गन्तोते गातमत्तमां नारदवाच
आश्चर्यं तस्य महात्म्यं कथितं भवद्ग्रतः प्रणामं च रे तत्र शरणं च समं ययुः नारदवाच ओमः व्रत ओमः व्रतवर मथ कृत्वा धर्मराजं विजित्य शिवपुर मथ लेभे मंत्र सिद्धिं च भूपः विजृणीमपि च कृत्वा यः करो त्यक्षारेण निवसति शिवलोके तस्य वस्यो महेशः इति देवी पुराणे श्री दुर्गा व्रतकथा समाप्तः। प्रेम से बोलिए दुर्गा महारानी की जय, अटल छत्र की जय, शेरोमाली मैया की जय। हर हर महादेव। नमः पार्वती पतये नमः।